पाय अनन्तरं सः पुनः लोकेशन ब्रह्मभ्यो वरदानं समाप्तम्, ब्रह्मभ्यो वरदानं समाप्तम्। इतः livestream.com भवतः पित्रे प्रेषितवान्, इतः दूरवाण्यमस्ति लिङ्क्। भवानपि लैव् अस्ति, भवानपि लैव् अस्ति। किं ओ पाचनम्, ओ पाचनम्, ओ एवम्, अस्तु अस्तु, पश्यतु पश्यतु, रुचिकरमासीत् वा? ಯಾರು
प्रदीपमहाशय, अटस्य बन्धने कः उद्देशः? अस्तु अस्तु, आरात्रं भवेत् इति उद्देशः आसीत् वा कदाचित्? अस्तु